ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 5 श्लोका 4। माया सन्निहितः माया सन्निहितः माया सन्निहितः अप्रविष्टवपुषा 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 माया सन्निहितो प्रविष्टवपुषा माया सन्निहितो प्रविष्टवपुषा माया सन्निहितो अप्रविष्टवपुषा साक्षी इति साक्षी इति साक्षी इति साक्षीति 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 गीतः भवान् गीतः भवान् गीतो भवान् गीतो भवान् गीतो भवान् माया सन्निहितो अप्रविष्टवपुषा माया सन्निहितो अप्रविष्टवपुषा माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् साक्षीति गीतो भवान् साक्षीति गीतो भवान् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैः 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 तां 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 भेदैः तां भेदैः तां भेदैः तां भेदैस्तां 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 प्रतिबिम्बतः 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 विविशिवान् जीवः अपि विविशिवान् जीवः अपि विविशिवान् जीवः अपि भेदैस्तां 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 प्रतिबिम्बतो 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 विविशिवान् जीवोऽपि विविशिवान् जीवोऽपि विविशिवान् जीवोऽपि न एव अपरः न एव अपरः न एव अपरः नैवापरः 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 भेदैस्तां प्रतिबिम्बतो भेदैस्तां प्रतिबिम्बतो भेदैस्तां प्रतिबिम्बतो विविशिवान् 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 जीवोऽपि नैवापरः जीवोऽपि नैवापरः जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः काल आदि प्रतिबोधिता काल आदि प्रतिबोधिता काल आदि प्रतिबोधिता कालादि प्रतिबोधिता
कालादिप्रतिबोधिता कालादिप्रतिबोधिता अथ भवता अथ भवता अथ भवता संचोदिता च संचोदिता च संचोदिता च स्वयं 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 संचोदिता च स्वयं संचोदिता च स्वयं संचोदिता च स्वयं कालादिप्रतिबोधिता अथ कालादिप्रतिबोधिता अथ कालादिप्रतिबोधिता अथ भवता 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 संचोदिता च स्वयं संचोदिता च स्वयं संचोदिता च स्वयं कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु माया सा खलु माया सा खलु बुद्धितत्त्वम् असृजत् बुद्धितत्त्वम् असृजत् बुद्धितत्त्वम् असृजत् बुद्धितत्त्वमसृजत् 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 यः असौ यः असौ यः असौ बुद्धितत्त्वमसृजद्योऽसौ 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 महान् उच्यते महान् उच्यते महान् उच्यते महानुच्यते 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 माया सा खलु माया सा खलु माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ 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 महानुच्यते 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 कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः मायासन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजद्योऽसौ महानुच्यते माया सा खलु
बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सा खलु बुद्धितत्त्वम् असृजत्योऽसौ महानुच्यते कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिता अथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितोऽप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितो अप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते माया सन्निहितोऽप्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयं माया सा खलु बुद्धितत्त्वमसृजत्योऽसौ महानुच्यते